श्रीगरुडकवचम् अथ गरुडकवचम् शिरो मे गरुडः पातु ललाटं विनता सुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुरार्चितः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्यसुतानुजः कण्ठं भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः नखान्नखायुधः पातु कक्षौ मुक्तिफलप्रदः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजः कटं पातु सुधाकरः ऊरू पातु महावीरः जाननी चण्डविक्रमः जङ्घे दण्डायुधः पातु गुल्फौ विष्णुरथः सदा सुवर्णः पातु मे पादौ साक्ष्यः पादाङ्गुली तथा रोमकूपानि मे वीरः त्वचं पातु भयापहा इत्येवं दिव्यकवचं पापघ्नं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं प्रणश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते शत्रुबन्धनात् एकेवारं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः वज्रपञ्जरनामेदं कवचं बन्धमोचनम् इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्।